त्रयोदशः दिनाङ्कः सहस्राधिकपञ्चविंशतितमः दिनमस्ति। अद्य वासरः शनिवासरः। अद्य वासरः शनिवासरः। अधुना अत्र श्रूयते रेकॉर्डिंग जायमानमस्ति वा एतस्य? प्रायशः पश्यामि। जायमानमस्ति। अधुना चर्चा आरभ्यते। अद्य किं चर्चितव्यमस्ति इति अद्यतन विषयं किञ्चित् वदन्तु भवन्तः। भवतां स्वातन्त्र्यम्, आपका स्वातन्त्र्य है। किम् अद्य चर्चयामः इति। अत्र विषयः चर्चा विषयः इति लिखामि। संस्कृतचर्चायाः अद्यतन चर्चा विषयः कः? भवतां मनसि किमपि अस्ति वा? विरामदिने किं करिष्यते इति। किम्? शनिवासर रविवासर तु विरामदिनं वर्तते। ओहो, शनिवासरे रविवासरे विरामदिनम् अस्ति। विरामदिने के किं करिष्यन्ति इति एकं खलु। एका विरामदिने के किं करिष्यन्ति। विरामदिने किं कुर्वन्ति, किं करणीयम् इत्यपि। किं कुर्वन्ति इति विषये अस्तु वदन्तु। अहं स्वरूपं कक्षायाः अधुना न जानामि। प्रथमवारम् एतादृशकक्षां स्वीकरोमि। तर्हि विरामकाले किं प्रचलति इत्यादि मम मुखमपि दृश्यते इति चिन्तयामि। मम शिरः बहु केशाः सन्ति। अहं तु शीघ्रं किं कर्तव्यं, केशकर्तनं कर्तव्यं। किञ्चित् कालानन्तरं करोमि इति चिन्तितमस्ति। अहं तु दृश्ये युष्मभ्यं मैं दिख रहा हूं। विरामकाले अद्य शनिवासरः भानुवासरः अस्ति। अहं तु किं करोमि, सामान्यं दिनं भवति। भोजनं किञ्चित् अधिकं स्वीकरोमि। किमपि विषयं विशेषं वदन्तु। आदौ स्वयं किमपि अस्ति चेत्, वर्षा भगिनी कुत्र अस्ति, कथमस्ति इत्यादि पृच्छामि आदौ। नमस्ते। नमस्ते, वदतु। किं वदामि, पृच्छतु, तत् अहं किम् उत्तरं दास्यामि। अधुना एकं कार्यं कुर्मः। किम् इत्युक्ते, भवन्तः किमपि पृच्छन्ति तर्हि वदामि। नो चेत् मम मनसि किम् आगच्छति पश्यामि एकवारम्। अत्र एकं संस्कृतपठनार्थं बहु उत्तमं पुस्तकम् अस्ति। संस्कृतप्रथमपुस्तकम् इति। कन्नडभाषायाम् अस्ति, किन्तु संस्कृतस्य विषये अपि अस्ति। तत्र प्रथमः पाठः प्रथमपुस्तकम् इति। अत्र संस्कृते लेखनार्थं प्रयासम् अनन्तरम् एकम् उपायं कर्तुं शक्नोमि। अग्रिमकक्षा आरभ्य तत्र गूगल एतद् भवति खलु, गूगल टेक्स्ट रीडिंग, टेक्स्ट रीड कुर्वन्ति खलु, एतत् सर्वं गूगल मध्ये स्थापयामि। सर्वमपि टेक्स्ट गूगल कॉपी करोति, अनन्तरं तत् देवनागर्यां कन्वर्ट् करोमि, देवनागरी लिप्यां। तत् सर्वम् अत्र संस्थाप्य तदपि चर्चयितुं शक्यते। बहु योग्यमस्ति एतत्।
बहु योग्याः पाठाः सन्ति अत्र, बहु तत् कन्वर्षन् मध्ये सरल। दोषाणि अपि सन्ति। नास्ति, अहं पश्यामि तत्, अहं पश्यामि, दोषान् अहम् अवलोकयामि। गतचर्चायां किं चर्चितं? गतचर्चायाम् एकं तु विष्णुसहस्रनाम चर्चा आसीत्, तद्विहाय सर्वं गुरुकुलस्य किं परिसर भवान् दास् परिसरं खलु दर्शित। परिसरं। तर्हि अद्य किं श्रोतुम् इच्छन्ति? भवतां मनसि किमस्ति? यस् इति कः अस्ति? तस्य नाम किं? यस्। नमो नमः। नमो मया नमः। बहवः विषयाः सन्ति। वदतु कृपया। एकः विषयः अस्ति यत् वयं पश्यामः संस्कृतभाषायां कृष्णवर्णः इति ब्लैक् अनुवादयते। कृष्णवर्णः अहं चिन्तयामि यत् ब्लैक् नास्ति, ब्लैक् श्यामः ब्लैक् अस्ति, कृष्णवर्णः नीलवर्णः अस्ति, यत् यथा पूर्णरङ्गितः अस्ति, यत् श्यामः यथा एषः वर्णः नीलवर्णः इति, एषः वर्णः कृष्णवर्णः, कृष्णवर्णः एवं न, खलु? कृष्णवर्णः एषः नास्ति, दोषः अस्ति। एषः श्यामवर्णः इति। एषः भवान् किं वदति? एषः श्यामवर्णः। आम्, एषः श्यामवर्णः। श्यामः, एषः नीलः इति। तद् नाम कृष्णवर्णः कथम् अस्ति? कृष्णवर्णः इत्यपि तस्य नाम इति। सम्यक् वा? मया लिखितं दृश्यते वा? आम्, श्यामः सम्यक् दृश्यते, नीलः। कृष्णवर्णः कथमस्ति? कृष्णबदरी कृष्णवर्णः अस्ति, किन्तु अहं कृष्णबदरी न दृष्टवान्। कृष्णबदरी अधुना कृष्णवर्णः इति एतत्तु आकाशनीलम् इति वदन्ति। नीलम् इत्युक्ते कृष्णः इत्येव वर्णः। नीलं नाम कृष्णवर्णः, नीलवर्णः द्वयमपि समानमेव अस्ति। इदमपि नीलमेव अस्ति। इदमपि नीलम् इति उच्यते, कृष्णः इत्यपि उच्यते। ओहो, अद्य अतिथिः समागतः गृहं प्रति। कः अतिथिः? अत्र पश्यन्तु, पुनः आगतः गौः। दृश्यते वा? आगत्य पश्यन्ति। सुन्दरी गोः। समानगौः आगच्छति वा? युष्मान् पश्यामि, अत्र अहं युष्मान् पश्यामि। अत्र अन्तः आगतः। अन्तः आगत्य किं चेष्टां करोति इति न जाने। तदेव पश्यामि। अधुना आगत्य अत्र पश्यति। समानेव आगच्छति वा? सा एव आगच्छति वा? गौ भिन्न भिन्न गौः आगच्छन्ति। सा एव गौः भिन्न भिन्न आगच्छन्ति। बहवः गावः सन्ति, नित्यं किञ्चित् भिन्नं। वयं किमपि भोजनाय दद्मः। अत्र पश्यन्तु, अत्रापि आगत्य गच्छतु गच्छतु। अहं बहिः प्रेषयामि। एतदेव वदति। गच्छ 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 गच्छ। प्रेषणमेव बहु कष्टं। किमपि उपायः करणीयः। कोऽपि उपायः। द्वारम् उद्घाटयामि चेत्, किन्तु एवं पादे तारं करोति।
गच्छतु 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 भो पृष्ठे अग्रे सर्वत्र सर्वेपि श्रूयते वा मम ध्वनिः? आम् आम् ओ रोटिका दानम् आम् रोटिकां रोटिकां खादति एतस्य जलेनापि भयं नास्ति। रोटिकां खादतु। अधुना गच्छतु। गृहस्य अन्तः किमपि नास्ति। राम गच्छतु। अहमेकं जैलं स्थापयामि। अत्रापि अस्ति। गावो में पुरतः सन्तु गावो में सन्तु पृष्ठतः इति एकः श्लोकः अस्ति। एषः तु अहं दण्डेन किञ्चित् भारयामि तथापि एषः न बिभेति एषा न बिभेति। गच्छ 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 बहु साधु। श्रूयते वा मम ध्वनिः? श्रूयते वा? श्रूयते श्रूयते बहु मन्दं श्रूयते। अहं द्वारं पिधास्यामि अधुना। दृश्यते वा मम स्क्रीन् अपि? आम् आम् दृश्यते। किन्तु एतदपि किञ्चित् मनोरञ्जनमेव अस्ति। मम बाल्ये टीवी इत्यादि दर्शनं भवति खलु। एका क्रीडा अस्ति। बहु अनन्तः आगच्छति तत् बहिः प्रेषणम्। जलं जलं एवमस्ति स्थितिः। द्वार अस्तु क्षम्यतां सर्वेभ्यः क्षम्यताम्। एवं स्थितिः अस्ति। द्वारम् अधुना पिहितमस्ति। अधुना चिन्ता नास्ति। सापि संस्कृतचर्चा श्रवणाय आगता। संस्कृतचर्चामपि शृणोति सर्वं करोति। अधुना वयं चर्चां कुर्मः। निश्चिन्तचर्चा। चिन्तां विना चर्चां कुर्मः। एकः श्लोकः अस्ति। किमस्ति तत्र? गावो में पुरतः सन्तु गावो में पुरतः सन्तु गावो में सन्तु पृष्ठतः गावो में हृदये नित्यं। श्रूयते वा? आम् हृदये नित्यम्। आम् श्रूयते। गवां मध्ये वसाम्यहम् इति एकः श्लोकः अस्ति। मम पृष्ठतः गावः अस्ति। मम पुरतः गावः अस्ति। मम पृष्ठतः गावः अस्ति। अहं गावान् मध्ये निवसामि। एवम् एकः श्लोकः अस्ति। गावो में पुरतः सन्तु मम पुरतः गावः भवन्तु। गावो में सन्तु पृष्ठतः पृष्ठतः अपि गावः भवन्तु।
गावो मे हृदये नित्यं मम हृदयेऽपि गावः भवन्तु गवां मध्ये वसामि मयि गावः भवतु गोषो अहं भवतु इति गवां मध्ये अहं भवामि इति। किमर्थं भारतस्य तु परम्परा अस्ति गवां विषये बहु प्रीतिः। गौः एकः सात्विकप्राणिः इति उच्यते। गौः तत्र गौः पुनः हरिणः हिरण् इति हिंदी भाषा गौः हरिणः तस्य स्पर्शेण मनश्चाञ्चल्यं किञ्चित् नश्यति नित्यस्पर्शेण कश्चन लाभः भवति इति वदन्ति धर्मज्ञाः। पुनः गावः यत्र सञ्चरन्ति तत्र धर्मः सञ्चरति इत्येवमपि वदन्ति। गवां सञ्चारेण धर्मसञ्चारः भवति धर्मवृद्धिः भवति तत्र गवां समीपे इति वदन्ति। एतत्तु प्रासङ्गिकम् एवमेव स्मरणे कृतवान् प्रसङ्गवशात् स्मरणे आगतम्। अस्तु अन्यः कोऽपि विषयः एतत् कृष्णवर्णः इति एषः कृष्णवर्णः इति उच्यते अत्रापि एषोऽपि कृष्णवर्णः एव एषोऽपि कृष्णः एव तत्र यथा नीलवर्णः इत्यपि उच्यते एषोऽपि नीलवर्णः एषोऽपि नीलवर्णः नीलः तमः इति वदन्ति नीलः तमः इत्युक्ते कृष्णः तमः इत्येव अर्थः। अधुना शैडो नीलः नीलस्तमः चलति नीलः इत्युक्ते ब्लू शैडो इस् गोइंग इति यथा तमः इति एवं स्वीकुर्मः चेत् कश्चन गच्छति कश्चन अस्ति तस्य तमः इति अत्र कुर्मः चेत् नीलः तमः इत्यपि इदम् उच्यते। एषः तमः नीलः तमः अथवा एषः कृष्णः अस्ति चेदपि नीलः तमः इत्येव वदन्ति। शैडो एवमस्ति नीलः तमः इत्येव वदन्ति। एवं वदन्तु अधुना अन्यत् किमपि अस्ति वा अन्यः कोऽपि समाचारः विचारः चर्चायोग्यविषयः अद्यतन चर्चायां किं किं जातम् आरंभ कैसे हुआ केवलं किमपि कः विषयः भवतु इति चिन्तनेन अग्रे गवां विषये आगतम् अनन्तरं नीलतमः नीलम् इति वर्णस्य विषये। तर्हि कः कः वर्णः किं किम् अस्ति इति एकवारं पश्यामः कौन कौन से वर्ण हैं। अधुना अत्र बहवः वर्णाः सन्ति। मुख्यरूपेण पश्यामः चेत् एषः रक्तवर्णः एषः रक्तवर्णः पुनः एषः केसरवर्णः प्रायशः एषः नास्ति। अधुना अत्र यदायाति सः एषः केसरवर्णः इति। अनन्तरं कः वर्णः एषः पीतवर्णः पीतं दर्शयामि अत्र कुत्र गतमस्ति एषः अस्तु भवतु। अत्र पीतवर्णः इति एकः अत्र अस्ति। एषः पीतवर्णः एषः हरितवर्णः एषः नीलवर्णः नील आकाशनीलवर्णः इति अथवा अन्यत् किमपि अथवा एषः तु नीलवर्णः
तत्रैव एवं गच्छामः चेत् कृष्णवर्णः, एषोऽपि नीलवर्णः एव, नीलः इत्येव पूर्णतया। किन्तु नीलवर्णस्यापि बहु बहु डार्क् नीलवर्णः इति कथं वक्तव्यं, बहु गाढनीलम् इत्युक्ते सम्पूर्णनीलवर्णः इति। एषः सम्पूर्णनीलवर्णः, एषः पूर्णनीलवर्णः नास्ति अत्र यदायते। एषः पूर्णनीलवर्णः नाम ब्लैक्, पूर्णनीलः। अत्र एवं गच्छामः चेत् किञ्चित् नीलवर्णस्य क्षयः किञ्चित् भवति इति। एतत् सम्पूर्णतया नीलवर्णः इत्येव, नीलवर्णे एव किञ्चित् भेदः अस्ति। अस्तु, एतत् वर्णानां विषये चर्चितम्। अग्रे क्षम्यतां, वयं पूर्णनीलवर्णः कपूतः अपि वदामः। कपूतः संस्कृतभाषायाम् अस्ति वा? कपूतवर्णः किमिति कपूतः पूर्णनीलवर्णः किं वदन्ति? पूर्णनीलवर्णः, आम्, कपूतवर्णः। वयम् एकं कपूत इति वा? कपूत इति वा? आम्, एकः पक्षी अस्ति, कपूतरनामः पिकासः। कबूतर इति हिंदी भाषायां कपोतः इति वदन्ति। कपोतः इति, कपोतस्य वर्णः तथा भवति वा? पिजन् इति वा? ईरानदेशे अस्ति कपोतः। तस्य वर्णः एवं भवति वा? आम् आम्। ओहो, द्रष्टव्यं तस्य कपोतः। कपोत चित्र कपोतः इति आसनं किमपि आयाति। ओ, एतस्य तु धूसरवर्णः अस्ति खलु? धूसरवर्णः, कपोतस्य वर्णः धूसरः। एष वर्णः धूसरवर्णः। आम्, ईरानदेशे कपोतवर्णः नीलवर्णः अस्ति। कपोतः अस्ति, धूसरवर्णः नास्ति। एषः वा? एष वर्णः अस्ति वा? आम् आम्, एषः। किं कपोतवर्णः इति? तस्य शिरः कपोतवर्णः, नीलवर्णः अस्ति। सत्यं, सम्यक्। अस्तु, अधुना एतत् चर्चितम्। अधुना किमपि संस्कृतविषये अन्वेषणम् अस्ति चेत् किमपि संस्कृतविषये किमपि कुछ अन्ये सर्वेपि वदन्तु। भवताम् अधीनः अस्मि अहं, भवदधीनोऽहं, तर्हि यूयं यद् वदन्ति तत् करोम्यहम्। यूयं यद् वदथ तदहं करोमि। आप लोग जो बोलेंगे वो मैं करूंगा। अग्रिमकक्षायां किञ्चित् एकं संस्कृते कानिचन पाठ्यक्रमं स्वीकृत्य अहं पाठयामि अग्रिम शनिवासरे। तदर्थं प्रयासं करोमि। अस्तु, वैष्णवी भगिनी वदतु अधुना। एषः अपि वक्तुं शक्नोति, मेहरबादी महोदयः, अन्यत् किमपि। आचार्य जी, गीता का 16वां पढ़ा दीजिए। क्या पढ़ा लो? गीता का 16वां। गीतायाः सर्वाध्यायं पाठयतु इति, सभी अध्याय को पढ़ाओ।
षोडश हाँ 16वां अध्याय। अध्यायी। ओहो 16 अध्यायः गीतायाः। जी भगवद्गीता संस्कृते। अत्र श्लोकाः संलब्धाः सन्ति। एते अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् इति श्लोकाः सन्ति। अस्तु पश्यामः कति श्लोकाः सन्ति 16 अध्याये। 16 श्लोकाः वा? कति 24 श्लोकाः सन्ति। 24 श्लोकास् 24 श्लोकाः। अधुना अहम् उद्घाटयामि इदम् एकस्मिन् एतत् डौन्लोड् कर्तुं न शक्यते वा? शक्यते। सेव् टु फोटोस् सञ्जातमस्ति। अधुना अत्र योजयामि तच्चित्रम् अद्यतन पाठे योजनीयमस्ति एकं डॉक्युमेंट। कथं योजनीयमस्ति चित्रम् अहं न जानामि। अस्तु भवतु। अधुना एतदेव दृष्ट्वा पाठयामि। तत्र लिखितुं न शक्नोमि। एतदेकवारं पठितमस्ति अस्माभिः, हमने पढ़ लिया था, किन्तु पुनः पुनः पठनेन बहु लाभः अस्ति। 16 अध्यायः, तत्र प्रथमः श्लोकः, अन्तिमः श्लोकः, तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति श्लोकपर्यन्तम्। आदौ अभयं सत्त्वसंशुद्धिः इति। तत्र अध्यायस्य नाम दैवासुरसम्पद्विभागयोगः। अधुना import successful अत्र आगतमस्ति। अस्तु, दैवासुरसम्पद्विभागयोगः। तत्र भगवद्गीता विष्णुसहस्रनाम इत्यादि आयान्ति चेत् अहं किञ्चित् श्रान्तः भवामि। थोड़ा थक जाता हूँ उसको विवरण करने में, किन्तु भवतां पठितुम् इच्छा अस्ति, चर्चां कर्तुम् इच्छा अस्ति, अतः तद्विषये अत्र दैवासुरसम्पद्विभागयोगः इति अस्य अध्यायस्य नाम। देवस्य इदं दैवम् इति दैवं नाम देवस्य इदं दैवं, दैवासुर असुर दैवञ्च दैव संपत् असुर संपत् तयोः विभागः। दैवी संपत् आसुरी संपत् इति द्वयमस्ति। दैवी संपत् आसुरी इति द्वयमस्ति। तयोः दैवी संपत् आसुरी संपत्
दैवासुर संपत् इति उच्यते। दैवी संपत्, आसुरी संपत्, दैवासुर संपत्, तयोः विभागः, उन दोनों का विभाग दैवी दैवासुर संपद् विभागः, तादृशः योगः, तादृशः अध्यायः इत्येवम् अस्ति। अत्र दैवी संपद् आसुरी संपत् इति विषये तत्र उक्तमस्ति। अत्र आसुरीयम् इति एकं शब्दः आगतः। पुनः अत्र अभयं क्षमा दैवीम् इति अत्र एकवारम् आगतम्। दम संपत् दैवी, अत्र दैवी इति एकवारम् आगतम्। दैवी शब्दाः कुत्र कुत्र सन्ति? अत्र असुर दैव पुनः असुर इति। किमर्थम् अस्य अध्यायस्य नाम दैवासुर संपद् विभागयोगः इति अस्ति खलु? अतः दैवीमिति एकत्र, दैवी, आसुर एतादृश शब्दाः कुत्र कुत्र सन्ति? दैवो, आसुरम्, न शोचम्, अन्यत्र दम्भ, दुष्पूरम्, अस्तु। अत्र एवं बहवः तत्र शब्दाः सन्ति। ईश्वरोऽहम्, आढ्योऽपि जनवान् अस्मि, कोऽन्योऽसि सदृशो मया। बहु सम्यक् अस्ति। अहं वदामि, दैव असुर इति शब्दद्वयम् अन्विषन्तु अस्मिन् अध्याये कुत्र कुत्र सन्ति इति। योनिषु इति अत्र आसुरीं योनिमापन्नाः, अस्तु। अधुना दैवी आसुरी संपद् विषये केचन शब्दाः अत्र लब्धाः। अत्र प्रथमः विभागं कुर्मः, श्लोकाः विभागं कुर्मः, के विषयाः सन्ति मुख्यतः इति अस्मिन् अध्याये। दैवी संपत्, आसुरी संपत् द्वयोः विषये उक्तमस्ति इति मुख्यरूपेण ज्ञातम्। मुख्य रूप से दैवी संपत् और आसुरी संपत्, उत्तम गुणः दैवी गुणाः, आसुरी गुणाः इति विषये उक्ताः सन्ति। तर्हि क्रमशः कथम् उपदिष्टम् इति पश्यामः। अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः, दानं दमश्च यज्ञस्य स्वाध्यायस्तप आर्जवम्, अहिंसा सत्यमक्रोधस्त्यागश्शान्तिरपैशुकम्, दया भूतेष्वलोलुप्तं मार्दवं ह्रीरपचापलम्, तेजः क्षमा धृतिः शौचम्, अद्रोहो नीतिमानिता नातिमानिता, भवन्ति सम्पदं दैवीम् अभिजातस्य भारत इति एते त्रयः श्लोकाः, 3 श्लोक दैवी संपतः संग्रहणम् अस्ति। दैवी संपदों का संग्रहण इन 3 श्लोकों में है। वयं यदा टेलीग्राम मध्ये पूर्वं चर्चितम, जब हमने चर्चा कर रहे थे 16वां अध्याय में, हम एक एक श्लोक के लिए, एक एक गुण के लिए एक एक घंटा चर्चा किए थे। एक घंटा अस्माभिः चर्चिता। अभयम् इति विषये 1 घंटा चर्चिता, 1 घंटा हमने चर्चा किया। सत्व संशुद्धिः इति विषये अस्माभिः चर्चिता। अतः बहु एतत् समयः भवति। अहम् एकवारं लैपटॉप चार्ज मध्ये स्थापयामि। एतत् चार्ज मध्ये स्थापनीयम् अस्ति। बैटरी लो इति दृश्यते। अस्तु, स्थापितं। पुनश्चेतनम् आगतम् अस्माकं यन्त्रस्य। अस्तु, एक दिन हम चर्चा किए थे, तब भी हमें लगता था हम चर्चा पर्याप्त नहीं किए हैं। किमर्थम् इत्युक्ते एकैकः दैवी गुणः अपि अस्माकं हृदये अवतरितुं बहु प्रयासः अपेक्षते। अभयम् इति एकं हृदये प्रविशति चेत् बहु समयः स्वीक्रियते, तदर्थं बहु श्रमः अपेक्षते। भयम्। तर्हि प्रथम श्लोकत्रयं दैवी संपदां संग्रहः अस्ति, दैवी संपदों का संग्रह रूप में है। पहले
अत्र किमस्ति दैवी संपत् तत्र दैवी गुणाः इति चिन्तयामि दैवी गुणाः दैवी गुणों के बारे में कौन कौन से दैवी गुण हैं ये पहले 3 श्लोक में कहा गया अनंतरम दंभो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ संपदमासुरीं दैवी अत्र द्वितीये किं लिखितमस्ति आसुरी संपद्विषये उक्तमस्ति द्वितीयेषु आसुरी संपत् द्वितीयः भागः दूसरा भाग में चौथा श्लोक दैवी संपद विमोक्षाय निबंधाय आसुरी इति शब्दः अत्र पुनः आगतः निबंधाय आसुरी मता माशु च संपदं देवीम् अभिजातोऽसि पाण्डव माशु च संपदं दैवीम् अभिजातोऽसि तत्र तृतीयं किमस्ति तृतीयः दैवी संपदा किं भवति व्हाट वी गेट फ्रॉम दैवी संपत् अथवा दैवासुर संपत् फलम् इति चिन्तयामः दैवासुर संपत् फलम् रिजल्ट ऑफ दैवासुर संपत्ति इति तृतीय श्लोकः एवं चतुर्थः श्लोकः दैवो भूत सर्गो द्वौ भूत सर्गौ लोकेस्मिन् माशु च संपदं दैवीम् अभिजातस्य पांडव अर्जुन तुम दैवी संपत् में जन्म किए हो स्वयं दैवी संपदि जन्म प्राप्तवान् असि तर्हि मा शुचः शोकं मा कुरु इति आगतम् मा शुचः संपदं दैवीम् अभिजातस्य भारत तर्हि संपद इति पद पुनरागते किम् संपत् इति पद पुनरागति नाम पुनरागच्छति वारं वारं संपत् नाम किम् अस्ति सम्यक् पद्यते इति संपत् इति वा तत्र डिक्शनरी मम समीपे दूरवाण्याम् अस्ति अनन्तरं पश्यामि संपत् इत्युक्ते यथा धनसंपत् इति वदन्ति धनलक्ष्मीः इति विद्या संपत् विद्या धनम् इति अर्थः संपत् नाम धनम् इत्यर्थः दैवी धनं दैवी संपत् आसुरी संपत् आसुरी धनम् इति ज्ञातं वा वेल्थ इति अर्थः किन्तु संपत् इति शब्दस्य मूलं किमस्ति व्हाट इज रूट अहं दृष्ट्वा वक्तव्यं देखकर बोलता अधुना रूट वर्ड तत्र किं वदति इति सम्यक् पद्यते इति संपत् वा अच्छे तरीके से ले जाता है चलता है इति अहं न जानामि सम्यक् किम् इति अनन्तरं पश्यामः संपत् इति सर्गौ लोकेस्मिन् दैव आसुर एव च दो भूत सर्ग हैं दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु दैव द्वौ भूत सर्गः अधुना आसुर संपत् विषये कथयतु इति पीठिका अस्ति प्रवृत्तिञ्च निवृत्तिञ्च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्पर संभूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्ता परममेयान् आसुरी विषये एव बहु उक्तं निरन्तरं एते सर्वेपि श्लोकाः सारे श्लोक एव्री श्लोक सर्वेपि श्लोकाः आसुरी संपद् विषये अस्ति कामोपभार्गपरमा एतावदिति निश्चिताः आशा आपाशशतैर्बद्धा कामक्रोधपरायणाः
ईहन्ते कामभोगार्थं न्यायेनार्थ संजान इदमद्य मया लब्धं प्राप्स्ये मनोरथम् इत्यादि मनोरथम् इदमस्ति इदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्ये चापरानपि आढ्योऽभिजनानस्मि अनेकचित्तविभ्रान्ताः आत्मसम्भाविताः स्तब्धाः अहङ्कारं बलं दर्पं तानहं द्विषतः क्रूरान्। ओहो अधुना एतावत् पर्यन्तं किं मे शृणु इति आरभ्य मुझसे सुनो यहां से आरंभ करके कहा श्लोकः मामात्म परदेशेषु प्रद्विषन्तो अभ्यसूयकाः इति आसुरी संपद विवरणम्। आसुरी संपद विषये विवरणम् अस्ति। आसुरी संपद विषये विवरणम्। अनन्तरं तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यहम् अजस्रमशुभान् आसुरीष्वेव योनिषु। तर्हि एतेषां दंडः, इनका दंड क्या है? व्हाट इज द पनिशमेंट? पनिशमेंट अहं कन्नड भाषायां लिखामि वा? अस्तु क्षम्यताम्। एतेषां दंडः पनिशमेंट ऑफ आसुरी गुणसम्पन्नाः। पनिशमेंट आसुरी गुणसम्पन्नानां पनिशमेंट किमस्ति? आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति अधमां गतिं त्रिविधं नरकस्येदं दारं नाशितमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्। एतद्द्वयमपि श्लोकद्वयमपि तीसरा भाग है। अनन्तरं चतुर्थमस्ति तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति पराङ्गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः इत्युक्ते विषये कामक्रोध विषये, अनन्तरं शास्त्र विषये। अस्तु अधुना अस्माभिः सामान्यतया सामान्य रूप से अभी 16वां अध्याय 16वां अध्यायः पठामः इति केचन उक्तवन्तः, कुछ लोग ने कहा। तब हमने 16वां अध्याय में क्या क्या विषय है ये हमने निकाल लिए। वयं निष्कासितवन्तः के विषयाः सन्ति। प्रथमं किमस्ति? दैवी संपत् आसुरी संपत् दैवी संपद विषये गुणाः। प्रथमम् अस्माकं निष्कर्षम् अत्र लिखामि। हमारा निष्कर्ष क्या है वो मैं यहाँ लिखता हूँ। अस्तु अत्र किं किम् अस्ति? प्रथमं किं लिखितमस्ति? दैवी संपत् दैवी गुणाः दैवी गुणाः। ये के श्लोकाः? कौन कौन से श्लोक में? प्रथम द्वितीय तृतीय श्लोकेषु। प्रथम द्वितीय तृतीय श्लोकाः। श्लोकत्रयमस्ति। 3 श्लोकों में दैवी गुणाः इति विषये उक्तमस्ति। अनन्तरं द्वितीयं किमस्ति? आसुरी गुणः इति। द्वितीय श्लोके तत्र श्लोकः कः अस्ति? द्वितीयः तत्र चतुर्थः श्लोकः दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदम् आसुरीम्। अस्तु आसुरी आसुरी संपत् इति आसुरी गुणाः।
अत्र संपूर्ण भगवद्गीता किमस्ति? दैवी संपद अस्ति। संपूर्ण भगवद्गीता दैवी संपद उच्यते। केवलम् अस्मिन् अध्याये इन् दिस् चैप्टर आसुरी संपद विषये विस्तार रूपेण उच्यते। अतः आसुरी गुणाः इति शार्ट्ली एतत् किम् उक्तमस्ति चतुर्थ श्लोके। चौथी श्लोक में आसुरी संपत्ति के बारे में है। एवं पंचम श्लोके किमस्ति? दैवासुर संपत् फलम, दैवी संपदः फलम, रिजल्ट ऑफ दैवी संपत् एंड रिजल्ट ऑफ आसुरी संपत्। आसुरी गुणानां दैवी गुणानां फलम, दैवासुर गुणानां फलम, दैवासुर गुणानां फलम इति कः श्लोकः? पंचमः श्लोकः। पंचमः श्लोकः। अनन्तरं तृतीयः चतुर्थः विभागः। चौथे विभाग में क्या आता है? दैवो विस्तरशः प्रोक्तः, दैव तो विस्तार से कहा गया है। दैवो विस्तरशः, संपूर्ण भगवद्गीतायां दैवी संपद विषये विस्तार रूपेण उक्तमस्ति। आसुरीं चेति मां शृणु, आसुरी संपद विषये शृणोतु इति आरभ्य षष्ठ श्लोकादारभ्य आसुरी जनानां, आसुरी जन लोगों का प्रवृत्ति ही इति षष्ठ श्लोकादारभ्य कियत् पर्यन्तं? अष्टादश श्लोक पर्यन्तम्, 18 श्लोक तक। यहाँ तक एतावत् पर्यन्तम् आसुरी जनानां प्रवृत्तिः कथम्, आसुरी लोगों का स्वभाव क्या होता है, एवम् अस्ति। अनन्तरं तानहं द्विषतः क्रूरान् इति स्वभाविनां दण्डः इति 19 पुनः 20 श्लोकः। एवं दण्डः तयोः। अनन्तरं त्रिविधं नरकस्येधं संग्रहेण त्रिविध नरक, काम, क्रोध, लोभ। अत्र श्लोकः 21-22 एतत् संग्रहेण उच्यते। अनन्तरं तर्हि किं यशास्त्र विधिमुत्सृज्य वर्ष्यते काम न सिद्धिमवाप्नोति न सुखं न परां गतिम्। शास्त्र विषये शास्त्र महिमा इति अंतिम 23-24 इति श्लोक। एते विषयाः सन्ति। इतने विषय संग्रह से है। कति विषयाः? प्रथमः, द्वितीयः, तृतीयः, चतुर्थः, पंचमः, षष्ठः, सप्तमः। सप्त विषयाः मया तत्र विभाजिताः। 7 विषयों में मैंने विभाग किया। इदम् अध्यायं 7 विषयेषु विभागः कृतः। एकैकं विषयं स्वीकृत्य यदि पश्यामः तर्हि बहु अस्ति। पठामः चेत् बहु अस्ति। पढ़ना प्रारंभ करेंगे तो समाप्त नहीं होगा। किमर्थम्? अस्माकम् अन्तः आसुरी गुणाः बहु सन्ति। अतः दैवी गुणानाम् अनुसंधानं बहु समयः स्वीक्रियते, बहुत समय लिया जाता है। अधुना अभयम् इति विषये एव अस्माभिः
एक घंटा चर्चिता किंतु अग्रिम क्षणम भयम भवति। एक घंटा हमने चर्चा किया, अभय दैवी संपत् है, दैवी गुण है, अभयम भयम नास्ति। किमपि भयम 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 इति जीवनं भवति खलु। अत्र तत्र पश्यामश्चेत् भयं, किमपि कार्यं कुर्मः चेत् भयं, जीवामः चेत् भयं, मरणं कुर्मः चेत् मरणार्थं गच्छामः चेत् भयं, किमपि कमपि मिलामश्चेत् भयं, सर्वत्र भयमस्ति। किन्तु अभयं भयराहित्यम् इति। तर्हि तत्तु सह गुणः सर्वदा भवितव्यः, सर्वदा होना चाहिए। यथा प्रातः अभयम् अस्ति, रात्रौ भयम् अस्ति। प्रातः रात्रि आयाति, सुबह रात आता रहता है। कोऽपि प्रियः अस्ति चेत् अभयं, प्रियः गच्छति चेत् भयम् इत्यादि अस्ति। तर्हि अभयम् इति गुणः सर्वदा हृदये स्थितिः नास्ति तस्य। वेरी किं वदन्ति, बलात् न स्थितः, बल से वो बैठा नहीं, बहु बलात् न स्थितः अस्ति। अतः तर्हि एतदेकमस्ति। सत्त्वसंशुद्धिः मनःशुद्धिः इति प्रायशः। भाष्यं द्रष्टव्यं पुनः। ज्ञानयोगव्यवस्थितिः, ज्ञानयोगव्यवस्थितिः इत्युक्ते ज्ञानयोगे स्थितिः, ज्ञानयोगे भवितव्यम् इति। अहं विस्तारम् अन्येषाम् आचार्याणां सहायेन एव करोमि। उसका विस्तार, उस जो यहाँ शब्द जो दिया गया है उसका विस्तार किन्हीं आचार्यों का भाष्य देख करके हम कर सकते हैं। दानम दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। दानम, दानम इति विषये अस्माभिः दिनद्वयं चर्चितं, 2-3 दिन हमने चर्चा किया। बहु तत्र रेकॉर्डिंग सन्ति टेलिग्राम मध्ये। 16 अध्यायस्य आरंभिक रेकॉर्डिंग्स यदि शक्यते शृणोतु भवति। पहले जो रिकॉर्डिंग्स आते हैं 16वां अध्याय का पहले 3 श्लोकों का जो रिकॉर्डिंग्स है, तत्तु मम हृदयेपि ममापि आश्चर्यम्। आहा, मम मुखात् इत्युक्ते मम समीपे सामर्थ्यं नास्ति, मेरे अंदर सामर्थ्य नहीं है, फिर भी भवतां संगवशात्, आप लोगों के संगवश बहुत ही अच्छा चर्चा हुआ। परस्परम बहु उत्तम संवादः आसीत्, बहुत ही अच्छा संवाद था। तदा तस्य रिकॉर्डिंग्स टेलीग्राम मध्ये सन्ति, टेलीग्राम में उसके रिकॉर्डिंग्स है। पहले 3 श्लोकों का चर्चा बहु हृदय स्पर्शी चर्चा आसन्। बहु उत्तम परिणामः जातः मम तैः चर्चाभिः, ताभिः चर्चाभिः। उन चर्चाओं से मेरे हृदय में बहु उत्तम परिणाम, मम हृदय बहु उत्तम परिणामः जातः। वदन्तु। अधुना अग्रे अस्ति दम्भो दर्पोऽभिमानश्च कामः क्रोधः पारुषमेव च। अस्तु, एतत् सर्वं शार्ट्लि एव अधुना वदामि। पुनः भगवद्गीतां पठामः वा एवं माध्यमेन, वीडियो माध्यमेन? Tom, eka perashna hasti maya perashtaniyam pershaniyam behavan tabiat aniyar etayoho madiye samanat ya tabiat svikaroti kimartam aniyar naibe svikaroti कर्तव्यम दर्शनीयम करणीयम दर्शनीयम भावन कर्तव्यम न करणीयम स्वीकरोति किमर्थम अभ्यासवशात् अभ्यासवशात् करणीयम् इति वक्तुं शक्यते। कर्तव्यं, करणीयं, ज्ञातव्यं। भेदः नास्ति एतयोः मध्ये। भेदः नास्ति, अस्ति वा?
नास्ति पठितव्यम्। अहं न जानामि, स बहु विस्ताररूपेण अध्ययनं नास्ति, अतः भेदः अस्ति नास्ति इति भेदः न ज्ञायते मह्यं। भेद मुझे नहीं जाना, अहं न जानामि। पठनीयम् इति अस्ति। अस्तु, समयः अपि जातः, अग्रिमकार्याणि सन्ति। अधुना अत्रैव स्थगयामः वा? मम तु बहु धन्यवादं कथयितुम् इच्छामि सर्वेभ्यः। मम बहु लाभः अस्ति भवतां कारणात्। अहं किं वदामि। अहम् एकं इच्छामि। अत्र अहं तृतीय भवतः कारणात् तृतीय अध्याये पुनः चतुर्थ अध्याये अपि अहं किं कण्ठस्थ कृतवती। तत्र किं विना दृष्ट्वा एवं लिखितवती अध्याये पूर्ण। भवतु, किन्तु तृतीय चतुर्थ मम कारणात् इति वदति। अहं भगवद्गीतां न रचितवान्, अहम् अक्षरं न रचितवान्, किमपि मया न कृतमस्ति। किमर्थम् इत्युक्ते आदौ तो किम् अस्ति संस्कृते किमपि अहं तो न जानामि खलु, किन्तु इदानीं श्लोक पठित्वा ज्ञातुं शक्नोमि तस्य अर्थः किञ्चित्। तत्तु भवतः कारणात् खलु, अतः इदानीम् एवं भवति कि कण्ठस्थ करणीयम् अस्ति। अतः अहमपि एवं वारं वारं भगवद्गीता कण्ठस्थ पठितुं रुचि भवति। किमर्थम् इदानीं किञ्चित् तस्य अर्थः संस्कृते अपि ज्ञातुं शक्नोमि। तत्सर्वं तत् चर्चाया कारणात् खलु। अस्तु, किमपि कुर्वन्तु सन्तोषः भवतु, मनः सन्तोषः, तादृशं कार्यं कुर्वन्तु। मम तु किमपि नास्ति। अस्तु, सर्वेभ्यः धन्यवादः। पुनः चर्चायां श्वः विष्णुसहस्रनाम विषये चर्चां कुर्मः। धन्यवादः। धन्यवादः। शुभं भवतु। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।